श्रीगुरुभ्यो नमः। श्रीमते निगमान्तमहादेशिकाय नमः। श्रीमान् वेङ्कटनाथार्य कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। पूर्वतनभागे अस्माभिः महावीरवैभवम् इत्याख्यग्रन्थस्य मङ्गलश्लोकः दृष्टः। एतस्मात् भागादारभ्य साक्षात् ग्रन्थः परिशील्यते। एतत् परिशीलनम् इदं पुस्तकम् अवलम्ब्य क्रियते। अत्र विद्यमाना या व्याख्या वर्तते तस्य संज्ञा अस्ति जया इति। एवं जयाख्यव्याख्यानसहितं श्रीमहावीरवैभवम् इति यत् पुस्तकं वर्तते तमवलम्ब्यैव अयं कश्चन लघुप्रयत्नः क्रियते, येन अस्माकम् अवगमनं सुलभं भवेत् ग्रन्थस्य अस्य। गद्यमिदं जय जय महावीर महाधीर धौरेय इति सम्बोधनया आरभ्यते। यद्यपि गद्येऽस्मिन् रामायणस्य कथा एव विषयः, तथापि देशिकवर्याणां मुख्योद्देश्यं तु मर्यादापुरुषोत्तमस्य रामस्य स्तोत्रमेव। स्वामिकार्यं स्वकार्यं च युगपत् सम्पादयति इदं गद्यम्। अत एव प्रायः अस्य नाम रामायणगद्यमिति वा रामकथावैभवमिति वा अकृत्वा गद्यस्य अस्य संज्ञा महावीरवैभवम् इति कृतमस्ति। आरम्भे एव जय जय महावीर इति जेगीयते। अत्र जय जय इति वीप्सा अर्थात् विरुक्तिः आदरार्थं क्रियते। भवतु महावीरशब्दस्य को अर्थः? मह्यते पूज्यते इति महान्। स्वयम् अविकृतः सन् परान् विविधमीरयति विद्रावयति इति वीरः इत्युच्यते। आहत्य महांश्च असौ वीरश्च इति महावीरः। शूराः धीराः पराक्रमिणः राजानः रघुवंशे एव श्रीरामस्य पूर्वजाः बहवः आसन्। ततः परमपि अनेकाः सार्वभौमाः युद्धेषु अजेयाः राजानः असङ्ख्याकाः बभूवुः। एवं सति श्रीरामस्यैव महावीर इति सम्बोधनं कथं युज्यते? अत्र वर्तते किञ्चित् स्वारस्यं। यदि कश्चन राजा शूरो भवति तर्हि तस्य प्रजाः तु तं जेगीयन्त्येव। तस्य शत्रवस्तु तं येन केनचित् कारणेन द्विषन्त्येव। तस्य गुणान् ते मनागपि अङ्गीकर्तुं नोत्सहन्ते। महावीरस्य रघुवीरस्य श्रीरामस्य अयं प्रभावो वर्तते, येन त्रिलोकजिता मानधनेन रावणेन प्रतिपक्षेण स्वयम् अयं श्रीरामः सङ्कीर्तितः। यथा रामायणे युद्धकाण्डे एतत् श्लोकद्वयं स्वयं रावणस्य वचनं। युद्धकाण्डे 27तमसर्गे 10 श्लोकः एवं वर्तते। अहोनु बलवान् रामो महदस्त्रबलं च वै यस्य विक्षममासाद्य राक्षसाः निधनं गताः इति। तदनन्तरम् 11तमः श्लोकः तम्मन्ये राघवं वीरं नारायणमनामयं तद्भयाद्धि पुरी लङ्का पिहितद्वारतोरणा इति। रावणः युद्धान्ते रामं दृष्ट्वा तस्य पराक्रमं दृष्ट्वा स्वयं बिभेति। एवं स्वशत्रुमुखादपि तस्य पराक्रमस्य प्रशंसा येन श्रुता तत्तादृशवीरस्य तु महावीर इति सम्बोधनं युज्यते खलु। इतः परं महाधीरधौरेय इति सम्बोधनं दृश्यते। आपाततः पश्यामश्चेत् वीरः धीरः शूरः इत्यादि शब्दानां समानार्थकत्वं ज्ञायते। किन्तु अस्ति किञ्चित् वैलक्षण्यं धीरशब्दस्य। वीरशब्दस्य स्वारस्यं किम् इति दृष्टं पूर्वम्। अधुना धीरशब्दस्य को अर्थः, तत्र कः विशेषः इति परिशीलयामः।
वस्तुतः वीरशब्दस्य प्रायशः भौतिकी शक्तिः, शस्त्रास्त्रप्रयोगेषु कुशलता इत्यादिकं वर्ण्यते। धीरशब्देन तावत् मानसिकी शक्तिः, तस्याः प्रभावः गृह्यते। युद्धादिव्यवहारेषु यावत् भौतिकशक्तेः आवश्यकता भवति, तावद्वा ततोप्यधिकप्रमाणेन वा मानसिकदार्ढ्यस्यापि अपेक्षा भवति। अत एव धिया रमन्ते इति धीराः इत्युच्यते खलु। एवञ्च धीरशब्दस्य निर्वचनं विकारहेतौ सति विक्रियन्ते येषां न चेतांसि तयेव धीराः इत्यत्रापि लभ्यते। यत्र बुद्धेः विकारस्य अवकाश एव नास्ति, तत्र तु सर्वे धीराः, सर्वे स्थिरचित्ता एव। किन्तु विकारहेतौ अर्थात् विकारस्य हेतुरस्ति यत्र, तादृशसन्दर्भेषु येषां चेतांसि न विचलन्ति प्रचलन्ति वा, ते एव वास्तविकतया धीराः इति कथ्यन्ते। भगवतः श्रीरामस्य अनेकाः गुणाः, तत्र धीरत्वं कुत्र अवगन्तुं शक्यते अस्माभिः, अर्थात् अस्य गुणस्य प्रमाणं कुत्र लभ्यते इत्युक्ते, अयोध्याकाण्डे दशरथेन प्रातराहूय त्वमेव महाराजः श्वः आरभ्य पट्टाभिषेकार्थं सिद्धो भव इति पितुः कथनावसरे वा, ततः परं कञ्चित् कालानन्तरं चीरधरो भूत्वा भवता 14 वर्षाणि यावत् वने वासः कर्तव्यः इति विमातुः निर्णयकथनानन्तरं वा भगवतः श्रीरामस्य मनः न किञ्चिदपि चचाल। अत्रैव अस्माभिः एतादृशगुणस्य प्रमाणं द्रष्टुं शक्यते। एवं महान्तश्च ते धीराश्च महाधीराः इति कृत्वा महाधीरशब्दस्य विवरणं जातम्। अग्रे धौरेयः, जय जय महावीर महाधीर धौरेय इति शब्दः वर्तते। धैर्यगुणसंयुक्तः इत्यर्थः। पुनरत्र धैर्यं नाम किम् इति प्रश्नो भवति। शोकवस्तु समवधानेपि निश्शोकत्वं धैर्यम् इत्युच्यते। धैर्यमिति गुणविशेषः रामस्य सम्पूर्णे रामायणे दरीदृश्यते। यतोहि अयोध्याकाण्डादारभ्य युद्धकाण्डपर्यन्तमपि सीतारामयोः गाथा आधिक्येन दुःखसन्तप्ता एव। किन्तु यदि एकमुदाहरणं वा वक्तव्यं तर्हि अयोध्याकाण्डे यदा सीतारामलक्ष्मणाः अरण्यवासाय प्रस्थिताः, तदा परिजनाः, परिवारजनाः, प्रजाः सर्वेऽपि शोकसागरे निमज्जिताः। तत्र सर्वदा राजप्रासादेषु राजोचितवसनालङ्कृता सीता वल्कलधारणे असमर्था सती कष्टमनुभूता। तदानीं श्रीरामः धावन् गत्वा क्षीरधारणे सीतायाः सहाय्यं कृतवान् इति उल्लिखति वाल्मीकिमहर्षिः। तदुक्तं रामायणे, तस्यास्तत् क्षिप्रमागत्य रामो धर्मभृताम्बरः चीरं बबन्ध सीतायाः कौशेयस्योपरि स्वयम्। एवं शोके सत्यपि धर्मच्युतिः कदापि न कृता श्रीरामेण। अत एव देशिकवर्यैः धौरेय इति शब्देन सम्बोधितः श्रीरामः। इतः परम् उच्यमानानि गद्यानि बालकाण्डे वाल्मीकिविरचित श्रीमद् रामायणे विद्यमानान् विविधघट्टान् परिलक्ष्य विरचितानि वर्तन्ते। तेषाम् अनुभवः अग्रिमेषु भागेषु क्रियते। स्वस्ति। कवितार्किकसिंहाय कल्याणगुणशालिनि श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।